ॐ सदानिम्बवृक्षस्य मूलादिवासात् सुधास्राविनं तिक्तमप्यप्रियन्तं तरुङ्कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथम्। ॐ सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्यादिसेवां नृणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। ॐ प्रथमं साईनाथश्च द्वितीयं द्वारकामायिने तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सल पंचमं परमात्मा च षष्ठं च शिरिडीवासश्च सप्तमं सद्गुरुनाथश्च अष्टमं अनाथनाथक नवमं निराडम्बश्च दशमं दत्तावतारक एतानि दशनामानि त्रिसंज्ञं यः पठेन्नर सर्वकष्टभयान्मुक्तः साईनाथ प्रियो भवेत्। ॐ सदानिम्बवृक्षस्य मूलादिवासात् सुधास्राविनं तिक्तमप्यप्रियन्तं तरुङ्कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथम्। ॐ सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्यादिसेवां नृणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। ॐ प्रथमं साईनाथश्च द्वितीयं द्वारकामायिने तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सल पंचमं परमात्मा च षष्ठं च शिरिडीवासश्च सप्तमं सद्गुरुनाथश्च अष्टमं अनाथनाथक नवमं निराडम्बश्च दशमं दत्तावतारक एतानि दशनामानि त्रिसंज्ञं यः पठेन्नर सर्वकष्टभयान्मुक्तः साईनाथ प्रियो भवेत्।